इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य उक्तवान् यत् सर्वकारः भारतम् आत्मनिर्भरं कर्तुं सततं विकासपथे कार्यरतः अस्ति। अर्थव्यवस्थायां लघुद्योगाः महत्वपूर्णां भूमिकाम् आवहन्ति। राष्ट्रपति भवने भारतीय राजस्व सेवायाः प्रशिक्षाधिकारिणः सम्बोधयति राष्ट्रपति पदासीना श्रीमती द्रौपदी मुर्मुः प्रोक्तवती यत् विकासस्य स्थायित्वं समावेशित्वं च कर्तुं संसाधनानां प्रबन्धनं कुशलतापूर्वकं निष्पक्षतया च करणीयम्। महाराष्ट्रस्य खाद्यापूर्ति मन्त्री अथ च नागरिक सुरक्षा मन्त्री धनञ्जय मुण्डे स्वस्य त्यागपत्रं मुख्यमन्त्रिणे देवेन्द्र फडणवीसाय समर्पितवान्। जिनेवा नगरे मानवाधिकार परिषदः वैश्विक संसूचना सन्दर्भे संयुक्त राष्ट्र मानवाधिकारस्य प्रमुखस्य वोल्कर तुर्क इत्यस्य टिप्पणी भारतेन दृढतया निरस्तीकृता। अपि च संयुक्त राज्य अमेरिका देशे द्वितीये बृहत्तमे राज्ये टेक्सस नगरे प्रायः 60,100 जनाः मिसल्स रोगेन पीडिताः सन्ति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य उक्तवान् यत् सर्वकारः भारतम् आत्मनिर्भरं कर्तुं सततं विकासपथे कार्यरतः अस्ति। अधुना च एतदर्थं परिष्कारेषु तीव्रता आनीयते। तेनोक्तं देशेन गत 10 वर्षेषु स्वप्रतिबद्धता परिष्कारान् प्रति, आर्थिकानुशासनं प्रति, पारदर्शितां च प्रति प्रदर्शिता अस्ति। लघुद्योगानां विषये चर्चयता श्रीमोदिना उक्तं यत् अर्थव्यवस्थायाम् एते उद्योगाः महत्वपूर्णां भूमिकाम् आवहन्ति। प्रधानमन्त्री दृश्य श्रव्य माध्यमेन वित्त संकल्पनापत्रानन्तरं लघुद्योगानां विषये भाषमाणः आसीत्। बीते 10 वर्षों में भारत ने लगातार रिफॉर्म्स, फाइनेंशियल डिसिप्लिन, ट्रांसपेरेंसी और इंक्लूसिव ग्रोथ को लेकर अपनी प्रतिबद्धता दिखाई है। कंसिस्टेंसी और रिफॉर्म्स का एश्योरेंस एक ऐसा बदलाव है जिसकी वजह से हमारी इंडस्ट्री के भीतर नया आत्मविश्वास आया है। मैं मैन्युफैक्चरिंग और एक्सपोर्ट से जुड़े प्रत्येक स्टेक होल्डर को ये विश्वास दिलाता हूं कि ये निरंतरता आने वाले वर्षों में ऐसी ही बनी रहेगी। व्यापार सरलीकरण संदर्भे सर्वकारस्य पदक्रमाणां विषये चर्चयता श्रीमोदिना उक्तं यत् वित्त संकल्पना पत्रे निर्माणस्य तथा च निर्यातस्य संदर्भे महत्वपूर्णाः पदक्रमाः उत्थापिताः सन्ति। मैन्युफैक्चरिंग और एक्सपोर्ट को लेकर भी बजट में महत्वपूर्ण फैसले किए गए हैं। साथियों, आज देश 1 दशक से भी ज्यादा समय से सरकार की नीतियों में इतनी कंसिस्टेंसी देख रहा है। प्रधानमन्त्री उक्तवान् यत् शोधः विकासश्च भारतस्य निर्माणाभिक्षमतायां महत्वपूर्णां भूमिकाम् आवहति। आधुनिक क्रीडनकानां, पादत्राणानां तथा च चर्मोद्योगानां क्षेत्रे भारतस्य क्षमतां विश्वं सम्यक्तया परिचिनोति। तेन एतेषु उद्योगेषु अग्रगण्याः निवेदिताः यत् ते केवलं दर्शकभूताः मा भवेयुः, अपितु वैश्विक आपूर्ति क्षेत्रे अवसरान् पश्येयुः। प्रधानमन्त्रिणा प्रोक्तं यत् अधुना मुख्यतया क्रियात्मकोत्पादानां निर्माणे एव अवधानं भविष्यति, येषां वैश्विकस्तरे अभियाचनं वर्तते। PLI प्रोडक्शन लिंक्ड इंसेंटिव इति योजनायाः अन्तर्गतं 50,000,000,000 निवेशः सञ्जातः अस्ति, तथा च 13,00,00,000,000 उत्पादनं सञ्जातमस्ति। आज 14 सेक्टर्स को हमारी PLI स्कीम का फायदा मिल रहा है। इस योजना के तहत 750 से ज्यादा यूनिट्स को मंजूरी दी गई है। इससे 1.5 लाख करोड़ रुपए से ज्यादा का इन्वेस्टमेंट आया है, 13 लाख करोड़ रुपए से ज्यादा का प्रोडक्शन हुआ है और 5 लाख करोड़ रुपए से ज्यादा का एक्सपोर्ट हुआ है। ये दिखाता है अगर हमारे एंटरप्रेन्योर्स, अगर उनको अवसर मिले तो वो हर नए क्षेत्रों में भी आगे बढ़ सकते हैं। महाराष्ट्रस्य खाद्यापूर्ति मन्त्री अथ च
नागरिक सुरक्षा मन्त्री धनञ्जय मुण्डे स्वस्य त्यागपत्रं मुख्यमन्त्रिणे देवेन्द्र फडणवीसाय समर्पितवान्। वार्ताहरैः सह संवादे श्री फडणवीसः प्रोक्तवान् यत् तेन श्रीमतः मुण्डे इत्यस्य त्यागपत्रं स्वीकृतमस्ति। मंत्री श्री धनंजय मुंडे इन्होंने अपने पद का इस्तीफा मुझे सौंपा। मैंने ये इस्तीफा स्वीकृत किया है और अगली कार्रवाई के लिए मैंने ये इस्तीफा राज्यपाल जी के पास भेज दिया है। अस्य त्यागपत्रस्य पृष्ठतः श्रीमतः मुण्डे इत्यस्य सहयोगिनः सन्तोष देशमुखस्य हत्यायां संलिप्तता वर्तते। विपक्षीदलानां सदस्याः भाजपायाश्च विधायकः श्री सुरेश मुण्डे इत्यस्य त्यागपत्रं वाञ्छन्ति स्म। जिनेवा नगरे मानवाधिकार परिषदः वैश्विक संसूचना संदर्भे संयुक्तराष्ट्र मानवाधिकारस्य प्रमुखस्य वोल्कर तुर्क इत्यस्य टिप्पणी भारतेन दृढतया निरस्तीकृता। जिनेवा नगरे संयुक्तराष्ट्र संघस्य भारतस्य स्थायी प्रतिनिधि श्री अरिन्दम बागचिः इत्ययं टिप्पणी निराधारा वर्तते इति प्रोक्तवान्। सः प्रोक्तवान् यत् एषा भूतलस्य वास्तविकतां न प्रतिबिम्बयति। भारतं विश्वस्य बृहत्तम लोकतन्त्रयुक्तः देशः अस्ति एतेन उक्तम्। The world's largest democracy continues to be a healthy, vibrant and pluralistic society. Unfounded and baseless comments in the update contrast jarringly with ground realities. Nothing illustrates this divergence more than the passing reference to Jammu and Kashmir, erroneously referred to as Kashmir, ironically in a year that stood out for that region's improving peace and inclusive progress, be it the large turnout provincial elections, the booming tourism or the rapid development pace. श्री बागचीः जम्मू कश्मीरस्य उच्च मतदान प्रतिशतं वर्धमानं पर्यटनं द्रुत विकासं च सबलं प्रतिपादितवान्। संयुक्तराष्ट्र संघस्य प्रतिवेदनस्य अति सरलीकरण विषये विषयाणां चयन विषये च भारतं चिन्तां प्रकटितवत्। अमेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यनेन यूक्रेनस्य सैन्य सहायता निरस्तीकृता। व्हाइट हाउस इत्यस्य एकः अधिकारी वार्ताहरैः सह अवदत् यत् राष्ट्रपतिः ट्रम्पः स्पष्टीकृतवान् यत् अमेरिका देशः शान्ति विषये केन्द्रितः अस्ति। तस्य सहयोगिनः अपि तस्मिन् लक्ष्ये प्रतिबद्धाः भवेयुः इति। अमेरिका देशः साहाय्यस्य विरामं कृत्वा समीक्षां कुर्वन्नस्ति यत् समाधाने कथं योगदानं भवेत्। एषः पदक्षेपः यूक्रेन देशस्य राष्ट्रपतिः वोलोदिमीर जेलेन्स्की इत्यस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्यस्य च मध्ये जाते विवादे कारणात् तस्य दिवसाभ्यन्तरे एव जातः। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। रक्षामन्त्री राजनाथ सिंहः प्रोक्तवान् यत् विविध युद्धानि अन्तरिक्षाधारित हस्तक्षेपाः अपरम्परागत संकटाः च सुरक्षातन्त्राय आह्वानं जनयन्ति। सः प्रोक्तवान् यत् आन्तरिक बाह्य सुरक्षायाः अतिव्याप्तेः कारणात् विश्वे सुरक्षा स्थितिः अधिकाधिकम् आह्वानपूर्वकं सञ्जातमस्ति। अद्य नवदिल्ल्याम् आन्तरिक सुरक्षायाः उन्नत प्रौद्योगिकी विषये उपवेशनं सम्बोधयित्वा असौ उक्तवान् यत् विद्रोहेण वामपक्षीय उग्रवादेन आतंकवादेन च प्रभावितानां क्षेत्राणां स्वस्य भिन्नाः समस्याः वर्तन्ते। सः समस्यासु विशिष्टं ध्यानं दातुं बलं प्रदत्तवान्। अद्य राष्ट्रपति भवने भारतीय राजस्व सेवायाः प्रशिक्षुधिकारिणः सम्बोधयति राष्ट्रपतिः प्रोक्तवती यत् विकासस्य स्थायित्वं समावेशित्वं च कर्तुं संसाधनानां प्रबन्धनं कुशलतापूर्वकं निष्पक्षतया च करणीयम्। सा प्रोक्तवती यत् देशस्य मूलसंरचना वर्धमाना अस्ति, प्राविधिक सम्पर्कः दूरतां न्यूनीकरोति, आर्थिक अवसराः च पूर्वापेक्षया अधिकतया सुलभाः सन्ति। अमेरिका देशे बृहत्तमे टेक्सस नगरे प्रायः 60,000 खसरा प्रकरणानि संसूचितानि। अस्य प्रकोपः मासान् यावत् भवितुम् अर्हति इति राज्यस्य स्वास्थ्य अधिकारिणः अवधानं प्रदत्तवन्तः इति वार्ताः।